श्रीभूस्तुतिः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सङ्कल्पकल्पलतिकामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पां विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। सङ्कल्पकल्पलतिकामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पां विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। त्वां व्याहृतिः प्रथमतः प्रणवः प्रियं ते संवेदयत्यखिलमन्त्रगणस्तमेव इत्थं प्रधीतविभवामितरेष्विधानीं स्तोतुं यथावदवनेक इवार्हति त्वां नित्यं हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुक्ताक्षरैरखिलदारिणि मोदमाना मादस्तनन्तयदियं मयि वर्तयेताः। सङ्कल्पकिङ्करचराचरचक्रवालं सर्वादिशायिनमनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ति वाचामभूमिरपि भूमिरसि त्वमेका वेदस्तृणावतिविहारपरिच्छदं ते विश्वं चराचरतया व्यधिविध्यमानम् अम्बद्वदाश्रिततया परिपोषयन्ति विश्वम्भरस्य दयितासि ततेकनामा सर्वं सहेत्यवनिरित्य चलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्यां नामान्यमूनि कथयन्ति तवानुभावम् तापाङ्क्षिपन् प्रसवितासु मनोगणानां प्रच्चाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति मादविलब्धपोषः शाकाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्यां विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः बेलेव विष्णुजलतेरपृथग्भवन्ति स्वाभाविकेव सुमतिश्रुतिभिर्विभाव्ये पत्योर्महिम्नि भवतीं प्रतिपन्नवासां शङ्के विमानवहनप्रतिमासमानाः स्तम्भे रमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन्मधुरिभुः प्रणयानुरोधात् वक्षस्थलेन वरुणालय राजकन्यां विश्वम्भरे बहुमुखप्रतिपन्नभोगः शेषात्मना तु भवतीं चिरसा ददाति क्रीडावराहदयिते कृतिनः क्षितीन्द्राः सङ्ग्रन्दनस्ततितरेऽपि दिशामदिशाः
आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्बद्वदङ्घ्रिरजसां परिणामभेदैः भूतेषु यत्त्वदभिमानविशेषपात्रं पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाध्यमेधत् प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैष करुणाजलतिः प्रजानाम् आज्ञादिलङ्घनवशादुपजात्तरोषः अन्नाय विश्वजननी क्षमया भवत्या सर्वावगाहनसकामुपयात्यवस्थाम् आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामपि नेतु कामे अन्तर्हितेतरगुणात् बलास्वभावात् औदन्वदे पयसि मज्जनमभ्यनैषीः पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगिसदने समुदीक्षितायाः पादाहताः प्रलयवारिदयस्तवासन् उद्वाहमङ्गलविते रुचिता मृदङ्गाः व्योमादिलङ्घिनि विभोः प्रलयाम्बुराशौ वेषन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपादैः दंशाविदारितमहासुरशोणिताङ्गैः अङ्गैः प्रियस्तव तदे परिरम्भलीलां सा ते भयोधिजलकेलिसमुत्थितायाः शैरन्द्रिकेव विदते नवमङ्गरागम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकादपत्रयसि विश्वमिदं गुणैस्वैः अध्यास्य भर्तुरधिकोन्नतमं सपीढम् भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यारमौक्तिकवदीपृशतैः पयोदेहे तापाणुपन्दशमनी जगतां त्रयाणां तारापदे स्फुरसि तारकिता निषेव आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धयेषु पतडिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आविर्मदैरमरदन्दिभिरुह्यमाणां रत्नाकरेण रुचिरां रशनागुणेन मादस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीमवयन्ति सन्तः निष्कण्टकप्रशमयोगनिषेवनीयां छायाविशेषपरिभूतसमस्तताभां स्वर्गापवर्गशरणिं भवतीमुशन्ति स्वच्छन्तसूकरवतूमवधूतपङ्काम् गण्डोज्ज्वलां गगनकुन्तलदर्शनीयां शैलस्तनीं तरलनिर्जरलम्बहारां श्यामां स्वदस्त्रियुगसूकरगेहिनि त्वं व्यक्तिं समुद्रवसनामुपयीं बिभर्षीं निःसंशयैर्निगमसीमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैर्मुनिभिः
प्रतीतैः पश्यन्त्यनन्यपरतीरसंस्कृतेन सन्दस्समाधिनयनेन तवानुभावम् सञ्जोतिता करुणया चतुरः पुमर्तान् व्यातन्वती विवितमन्त्रगणोपगीता सञ्चिन्तयसे वसुमती स्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडागृहीतकमलादिविशेषचिह्नां विश्राणिताभयकरां वसुदे सपूथिं दौर्गद्यदुर्विषविनाशसुधानदीं त्वां सञ्चिन्तयन् हि लभते धनधातिकारम् उद्वेलकल्मषपरं परितातमर्षात् उद्दंसितेन हरिमञ्जलिनाभ्यदृश्यम् आकस्मिकोऽयमधिगम्य यति प्रजानाम् अम्बध्वदीयकरुणा परिणाम एव प्रत्येकमब्धनियुतैरभिदुर्व्यबोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाचकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वं त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवगनेन विलम्बमाने रक्षाविदौदनुपृतामणकानुकम्पा मादस्वयं वितनुषे महतीमपेक्षाम् धर्मदृहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोजितं मां वैताणसूकरपतेश्चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमा त्वं तापत्रयीं निरवधिं भवती दयार्द्राः संसारगर्मजनितां सबधि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीं मायावराहदयिते मयिते कटाक्षाः तापत्रयीं निरवधिं भवती दयार्द्राः संसारगर्मजनितां सबधि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीं मायावराहदयिते मयिते कटाक्षाः पत्यो दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पण्णकसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पौत्रस्पर्शलसत्कपोलपलका पुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सहा पत्योर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पण्णकसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पौत्रस्पर्शलसत्कपोलबलका पुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सहा अस्येषा जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धा भक्तिप्रचय गुरुणा चेतसा संस्तुवानः यद्यत् काम्यं सपति लभते तत्र तत्र प्रतिष्ठाम् अस्येषा जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या
श्रद्धा भक्तिप्रचयकुरुणा चेतसा संस्तुवानः यद्यत् काम्यं सपति लभते तत्र तत्र प्रतिष्ठाम् इति श्रीभूस्तुतिसम्पूर्णम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। ॐ